अथ चतुस्त्रिंशदशकम् श्रीरामावतारम् गीर्वाणैरर्थ्यमानो दशमुखनिधनम् कोसलेश्वरस्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा ददोषि दशरथक्ष्माभृते पायसाग्र्यम् तद्भुक्त्या तत्पुरं ध्रीष्वपिति सृषुसमं जातगर्भासु जातः रामस्त्वल्लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातः यातो भूस्तातवाच मुनिकथितमनुद्वन्द्वशान्ताध्वखेदः नृणां त्राणाय बाणैर्मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वास्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यं मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पथि पदरजसा प्राप्य वैदेहगेहम् भिन्दानश्चन्द्रचूडं धनुरवनिसुतामिन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठथास्त्वं त्रिभिरपि च समम् भ्रातृवीरैः सदारैः आरुन्धाने रुषान्धे भृगुकुलतिलके सङ्क्रमय्यस्व तेजः याते यातोऽस्य योध्यां सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासं तातारब्धोऽभिषेकस्तव किल विहतः केकयाधीशपुत्र्या तातोक्त्या यातु कामो मनमनुजवधूः संयुतश्चापधारः पौराणारुध्यमार्गे गुहनिलयगतस्त्वं जटाचीरधारी नावासन्तीर्य गङ्गामधिपदवि पुनस्तं भरद्वाजमारात् नत्वा तद्वाक्यहेतो रतिसुखमवसश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्त्वाम्बुतस्मै निदधिथ भरते पादुकां मेदिनीं च अत्रिं नत्वाथ गत्वा वनन्मतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलयश्चारुभोषारभङ्गीं नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या प्राप्तायाशूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासां दृष्ट्वैनां हृष्टचित्तं खरमभिपतितम् दोषणं च त्रिमूर्धं व्याहिंसीराशरानप्ययुतसमधिकांस्तत्क्षणादक्षतोष्मा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमायासारङ्गं
सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्दनिर्यापितभवदनुजां रावणस्तामहर्षीत् तेनार्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपायलाभात् भूयस्तन्मीं विचिन्मन्नहृतदशमुखस्त्वद्वधूं मध्वधेनेत्युक्त्वा याते चटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धं जघनिथशबरीं प्रेक्ष्यपम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश इति चतुस्त्रिंशदशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते।